Once again, the mothers, Mrs. Sima and Mrs. Kalabati at this time. Give it up for the brothers. हरि ओम तत्सत् श्री गोविंद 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 अस्य श्री भगवतो महापुरुषस्य श्री महाविष्णुः आज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीय प्रार्थे श्री श्वेता वराह कल्पे वैवस्वत मन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमे पादे क्रौञ्च द्वीपे रमणिका वर्षे ऐन्द्रखण्डे मेरोः पश्चिमे पार्श्वे अस्मिन् वर्तमाने व्यवहारिके चान्द्रमानेन अस्य प्रभवादि षष्ठी संवत्सराणां मध्ये श्री विकाली नाम संवत्सरे उत्तरायणे शिशिर ऋतौ माघ फाल्गुन मासे शुक्लपक्षे त्रयोदश्यां शुभ तिथौ शुभ स्थिर वासर युक्तायां शुभ नक्षत्र शुभयोग शुभकरण एवं सकल विशेषेण विशिष्टायां अस्यां शुभतिथौ श्री भगवते आज्ञया भगवते कैकर्य रूपं देवोत्तम देवता सार्वभौम श्रीमते अखिलांड कोटि ब्रह्मांड नायक श्री विघ्न निवारक संकष्ट हर सिद्धि नायक महागणपति श्री वरुण अंतर्यामिनं भगवन्तं पुंडरीकाक्ष देवता प्रसाद परिपूर्ण अनुग्रह कृपा कटाक्ष फल सिद्ध्यर्थं यजमानस्यावतोत्तरस्य वैवस्वतस्य यजमानस्य पीयूषवैनस्य यजमानस्य धर्मदण्डयाः सीमावयं नाम्ने यजमानस्य कुमारस्य अच्युतवयं नाम्नस्य कनिष्ठकुमारस्य अच्युतवयं नाम्नस्य बड़ा ज्यादा काम है बड़ा ज्यादा काम है देवी नाम्नी नाम्नस्य आनिक देवी नाम्नी साहस्य यजमानस्य प्रकाशमन्दिरस्य प्रकाशपति नाम्नी साहस्य क्षमस्तैर्ययोगेश्वर्याभ्यर्थं श्री महाप्रसाद परिपूर्णानुग्रहसिद्ध्यर्थं श्री महागणपति पूजां प्रदर्शये ओम गणानां हवामहे श्री महागणाधिपतये नमः। ध्यायामि ध्यानं समर्पयामि आवाहयामि रत्नसिंहासनं प्रकल्पयामि महागणपतये नमः।
महागणपते नमः अर्घ्यं समर्पयामि दिव्यपदार्थयोः पाठ्यं समर्पयामि मुखे आचमनं समर्पयामि अभिलाषस्नानं समर्पयामि स्नानानन्तरे ज्येष्ठाचमनीयं समर्पयामि महागणपतये नमः अलङ्करणार्थे दुग्धस्योपरि हरिद्रायामि दिव्यपरिमल श्रीमन्त्रयामि पवित्रार्थमाभरणार्थम् अक्षतां समर्पयामि पुष्पैः पूजयामि महागणाधिपतये नमः दिव्य अमार्चनपूजां च करिष्ये अवादिकृष्णमहागणाधिपतये नमः ओम सिद्धाय नमः ओम एकदन्ताय नमः ओम कपिलाय नमः ओम कपिलाय नमः ओम गज कर्णकाय नमः ओम लंबोदराय नमः ओम विकटाय नमः ओम विघ्नराजाय नमः ओम धूम केतवे नमः ओम गणाध्यक्षाय नमः बालचंद्राय नमः ओम कुमार गुरुवे नमः ओम मूषिका वामनाय नमः ओम स्कंद पूर्वजाय नमः ओम भैरवाय नमः ओम गजाननाय नमः ओम त्वयि मातुराय नमः ओम सकलकार्य विघ्न निवारक संकष्टहर सिद्धिविनायक महागणपतये नमो नमः महागणपतये नमः दिव्यां रूपं प्रकल्पयामि आदिनमक्षरीयामि महागणाधिपतये नमः दिव्यवेदं निवेदयामि ओम भूर्भुवः स्वाहा सत्यं प्रत्ययामि ओम प्राणाय स्वाहा अपानाय स्वाहा प्राणाय स्वाहा प्राणाय स्वाहा समानाय स्वाहा परब्रह्मणे नमः स्वाहा महागणाधिपतये नमः सुभोगराज्यं मनसां विप्रार्थनां समर्पयामि ओम वक्रतुण्ड महाकाय सूर्य कोटि समप्रभ निर्विघ्नं कुरु देवा सर्वदा कार्येषु सर्वदा ओम गौरी पुत्र गण अध्यक्ष सर्व विघ्न निवारक अस्मि कर्मणि सर्वस्मि निर्विघ्नं कुरु सिद्धये श्री विघ्न निवारक संकष्ट हर सिद्धि विनायक महागणपतये नमो नमः नित्य मनस अभीष्ट प्रार्थना समर्पयामि ओम नमो होरात्रे नमो गणपते नमो कामधुपे नमस्ते स्तुत्वाय मंत्राय विघ्ननाशने जपसदाय श्री वरदमूर्तये नमो नमः महागणपते नमः हरिवंशा विष्णुरत्नां समर्पयामि महागणपति प्रसादं शिरसादधामि हरिदोऽयं भूतं ब्रह्मविमहे इन्द्रस्य नित्यै माप्नातो सोमस्य स्यावरणसमीक्षाः राजाः ब्रह्मादिप्राणा जातवेदामुद्धिं ध्यानातो सुभाः सुभाः For a beautiful bride to be.
10 generations in the past, 10 generations in the future, including who will be performing the Kanyadana. Total 21 generations, they are getting the salvation at this moment. That's why this is called Sumuhurtam in the Sanskrit word. So, both of you. We have 35 people? Yeah. No, 28. Okay. शुभम भवतु इदमनस्य गोत्रोद्भवस्य क्लेशगोत्रोद्भवस्य कालेश्वरीनां देहस्य इदमनस्य धर्मगन्तयाः कलावतीनाम्नि इदमनस्य संगारेटी शर्मणः सावित्र्यन्मनाम्नि साकुटुम्बस्य लक्ष्मण रेड्डी शर्मणः कायम्मानाम्ने सह कुटुम्बस्य यजमान्याः मातापितुः जयम्मानाम्ने तिरुमल रेड्डिनां देहस्य वेंकट रेड्डिनां देहस्य नारायणम्मानाम्ने सह कुटुम्बस्य मम कुमारी विवाह महोत्सव काले दशानां पूर्वाणां दशानां परेषां मम आत्मनश्च एकविंशति कुल उत्तीर्णता सिद्ध्यर्थं कन्यादानम् अहं करिष्ये।
ओम आदित्यादि नवग्रह शुभफलामेषादयो राशयः नक्षत्राणि संयोगिकाश्चिततयस्तद्देवतास्तद्गणाः मासाब्धाऋतवस्तदगिर्वदेवता सन्ध्यादयो रात्रयः सर्वे स्थावरजङ्गमाः प्रतिदिनं कुरुतत्वां मङ्गलम् सुमुहूर्ता सावधाना सुलग्ना सावधाना श्रीलक्ष्मीनारायण ध्यान सावधाना श्रीकान्ताकुटकुम्भकुङ्कमनिधिरम्भो गुणानाम्निधिः पूर्वाचार्य कदम्बसेवितपरश्रीकां च रात्रागमाः कायान्ना भगवान् पुरान् पुरुषः कुर्यात् सदा मङ्गलम् सुमुहूर्ता सावधाना सुलग्ना सावधाना श्रीलक्ष्मीनारायण ध्यान सावधाना कल्याणानामविकलनिधिः कापि कारुण्यसीमा नित्यामोदा निगमवचसा मौलिमन्दारमाला सम्पद्दिव्यां मधुविजयिना सन्निधत्तां सदा मे सैषा देवी सकलभुवना प्रार्थना कामधेनुः सुमुहूर्ता सावधाना सुलग्ना सावधाना श्रीलक्ष्मीनारायण ध्यान सावधाना ओम कन्यां कनक संपन्ना कनक आभरणैः भूषितां दास्यामि कृष्णवे तुभ्यं ब्रह्मलोके जिगीषया कन्ये ममाग्रतो भूयात् साक्षिण्यां सर्व देवताः सालंकृताम् इमां कन्यां तुभ्यं स्वीकुरु श्रीहरि गुणीमहे गुणीत्वम्. That means today Sahitya and Lakshmi both are, they are not like their bride and groom. They are equal to goddesses Lakshmi and Narayana. Both of his Lakshmi Narayana Swarup is a god and goddesses form of that. So just the Kaleshwari Degar is saying, my daughter is very beautiful, she decorated with her whole ornament. Till today I took care everything. From today to entire the lifetime you will take care. So that is the main reason of the mantra system. Take this water 3 times. ओम हरे ओम कन्यां कनक संपन्नां कनकाभरणयुतां दास्यामि विष्णवे तुभ्यं ब्रह्मलोके जिगीषया कन्ये ममाग्रतो भूयात् साक्षिण्यां सर्वदेवताः सालंकृतामिमां कन्यां तुभ्यं स्वीकुरु श्रीहरि. अयं मुहूर्तः कन्यादानमुहूर्तदा शुभमुहूर्तोऽस्तु. स्वस्ति नः गृह्णन्तु सुप्रतिष्ठितमस्तु. अयं मुहूर्तः कन्यादानमुहूर्तदा शुभमुहूर्तोऽस्तु. स्वस्ति नः गृह्णन्तु सुप्रतिष्ठितमस्तु. अग्निपूजां च हरे ओम स्कंदलं कल्पयित्वा प्राचीय पुरुषस्य दक्षिणारंभमालिके तदोदिते पुरुषस्य दक्षिणारंभमालिके अवाकरो भिक्षातमं नृत्यान्द्रस्य अपौपस्पृश्य भूर्भौस्प्रोमिति अग्निं प्रतिष्ठाप्य विष्णुजलोवाक्यो यजेषं ददात्वित्वा अग्निं प्रागादिपरिस्तीर्य प्रागरकत्रयैः परिस्तरां निक्षिप्य दक्षिणतः प्रागत्रयैः परिस्तरां निक्षिप्य पश्चादिनात्रयैः परिस्तरां निक्षिप्य उत्तरतः प्रागत्रयैः परिस्तरां निक्षिप्य द्रव्याग्निमध्ये प्रणीतापात्रं निक्षिप्य प्रणीतायां मध्यरापूर्य अक्षतां विधीर्य प्रोक्षणे मध्ये दक्षिणतो निधाय आज्यपात्रे आज्यं विलाप्य दर्भाग्रे प्रच्छिद्य प्रक्षाल्य आज्य प्रत्यस्मृतो निधाय प्रत्युक्तिङ्गानां व्रतो निधाय तेष्पतिः शक्त्या ज्वलताग्नेन अवधूत्य व्रतविद्वास्य प्रत्युक्तिङ्गानां व्रतो
शक्ति अष्टोत्तर शतम् अष्टौ आहूत्वा हरिः ओं अग्नये नमः। ओम हरिः ओं अज्ञानाय सुखदाय अस्मान् विश्वान् देवैनानि विद्वान् योऽद्यस्मद्योदानमेनः भूयिष्ठान्तनमुक्तिभिरेव स्वाहा अग्नये नमः। ओम हरिः ओं आनयद्धशतने विरुद्धरं सहस्रमे वृणयाहि यज्ञं वायुस्मिन् हविषवादय स्वाहा यूयं पादस्वस्तिभिस्वदानाः स्वाहा वायुवेदं नमः। ओम हरिः ओं सत्ये नरदशा वर्तमाननिरेशमृतमक्षं च रम्येन सदारदेन देवयादि गुणा विकृष्णन् उद्वयं प्रवस्परे पश्यं ज्योतिरुत्तमं देवं देवप्रसूर्जन्मज्योतिरुत्तमं स्वाहा उदित्यं जातवेदं वहन्ति वेदवः ऋषे विश्वायु सूर्यं चित्रं देवानामुदगाधनीकं चक्षुर्मित्रस्य वर्णस्याग्ने स्वाहा आप्राज्यावापृतिकेनन्तरिक्षं सूर्य आत्मादिपदस्थितश्च स्वाहा तच्चक्षुर्देवहितं पुरस्तात् प्रक्षरत् पश्येम शरदश्यतं जीवेम शरदश्यतं नन्दाम शरदश्यतं मोदाम शरदश्यतं भवाम शरदश्यतं कृष्णवाम शरदश्यतं प्रभवाम शरदश्यतं हरिदास्याम शरदश्यतं स्वाहा ज्योतिषसूर्यं दृशे देवदगान्महतोर्णवाद्भाजमानः समावृषभो लोहिताक्षः सूर्ये वृतस्थिन्मनसा प्रणोतु स्वाहा अग्नये सृष्टकृते इदं नमः। ओम अग्नये नमः। मंत्रहीनं क्रियाहीनं भक्तिहीनं उदासीनं यत्पूजितं मया देव परिपूर्णं तदस्तु मे प्रायः चित्तानि अशेषानि तानि तपः कर्म क्रियादिवै तानि सर्वाणि अशेषानि श्रीकृष्ण नाम अनुस्मरणं पदं कृष्ण कृष्ण कृष्ण। अग्नये नमः। देवमनसा भीष्टवाक्यनां समर्पयामि अथ माङ्गल्यपूजां करिष्ये। ओम शिवोक्यं नमस्तेष्टं विष्ठायां स्यां श्रीरोष्ठिपदामेन प्रवर्तन्ते माङ्गल्यदेवता महालक्ष्मी पूजां च करिष्ये। ओम हिरण्यवर्णां हरिं स्वर्णरजतस्मृतां चन्द्रां हिरण्मयीं लक्ष्मीं जागरयतो महावः माङ्गल्यदेवताय महालक्ष्मी नमः ध्यायामि ध्यानं समर्पयामि तां महावाहकातवेरो लक्ष्मीं नमगामि यस्यां हिरण्यं हृदये इन्द्रां पुत्राणहं
मांगल्यदेवताय महालक्ष्मी नमः आवाहयामि अश्वपूर्वामृतमुद्यां हस्तारप्रबोधिनी श्रीमदेवी मुखप्रिय श्रीमादेवी कृष्णा मांगल्यदेवताय महालक्ष्मी नमः रत्नसिंहासनप्रकल्पयामि अश्वपूर्वामृतमुद्यां हस्तारप्रबोधिनी श्रीमदेवी मुखप्रिय श्रीमादेवी कृष्णा रामोस्त्रां हिरण्यप्रागरनाथां करण्यं तर्पयन्ति परमेश्वरां तत्त्वनाथां विभोक्ष्मीं आनन्ददेवताय महालक्ष्मी नमः अलङ्कृतमादेवी हरिद्रां तुलसीं धारयामि औग्रादस्नानं समर्पयामि आदित्यवर्णं तत्सविताः वनस्पतिस्तवक्षोरुमः तत्सुत्रादिवसां मायान्तरायाश्च लक्ष्मीः वैतमां देवसकर्तीर्तिष्ठन्नासः आदुर्भूतस्पराश्रयस्मिन् यत्नमतं दधातु मे ओम प्रकृति नमः ओम प्रकृति नमः ओम विद्याय नमः ओम सर्वभूतैरप्रदाय नमः सुखाय नमः ओम विद्याय नमः ओम सर्वभूतैरप्रदाय नमः ओम सुखाय नमः विभूत्यै नमः ओम सर्वभे नमः ओम परमात्मिकाय नमः ओम वाच्य नमः पद्मालयाय नमः पद्माय नमः श्रीये नमः स्वाहाय नमः सदाय नमः सदाय नमः विद्याय नमः धन्याय नमः लक्ष्मी नमः कृष्णाय नमः विभावाय नमः लक्ष्मी नमः लक्ष्मी नमः वित्ताय नमः सदाय नमः सदाय नमः पुराय नमः कांताय नमः क्षमाय नमः क्षीरसंभवाय नमः ग्रहपदाय नमः हरि नमः अनघाय नमः देवलभाय नमः शोकाय नमः सुरान्मदीप्ताय नमः लोकशोकविनाशिने नमः दक्षिणाय नमः लोकमान्ते नमः लोकप्रियाय नमः पद्महस्ताय नमः पद्माक्षे नमः पद्मसुन्दरे नमः पद्मोद्भवाय नमः पद्ममुखे नमः पद्मप्रियाय नमः रमाय नमः पद्मनारायणाय नमः देवी नमः पद्मिनी नमः पद्मनिधे नमः पुण्यमुखाय नमः सुप्रसन्नाय नमः प्रसादाय नमः प्रभाय नमः दुर्योधनाय नमः चन्द्रसहोदराय नमः चतुर्भुजाय नमः चतुर्भुजाय नमः आश्वादराय नमः विष्णुदेवाय नमः शिवाय नमः सत्ये नमः ओम नारायण कृष्णदेव नमः श्रीमदार्पणाश्री नमः पीयूषे नमः शांताय नमः नमः श्रीमद्भास्करे नमः मीनालयाय नमः रारोहणं यशस्वी नमः सुंदरां सुंदरांगं हरिये नमः हेममालिनी नमः धनधान्यं नमः सिद्धे नमः सौम्याय नमः शुभप्रदाय नमः दुर्गेश्वराय नमः संयुक्ताय नमः शुभाय नमः प्राकाराय नमः संतोषाय नमः मंगलदेवी नमः कृष्णप्रसन्नाय नमः कृष्णवती नमः कृष्णाक्षी नारायण समाधिराय नमः गायत्री संस्कृतिदेवी सुभोगवाय नमः महालक्ष्मी मातृ भाष्य शिवात्रा नमः सुप्रताय नमः उमेश्वरी नमो नमः महालक्ष्मी मंगलदेवताय महालक्ष्मी नमो नमः सर्वोपचारार्थे मंगलदेवताय महालक्ष्मी नमो नमः दिव्य प्रसादीष्टवर्धनां समर्पयामि आवाहितश्री मंगलदेवताय नमः धूपदीप सेवापदाराः प्रसादीष्टवर्धनां समर्पयामि श्रीमदादिनारायणस्य ज्ञानशक्त्यानन्दकल्याणगुणगणैकदानस्य अद्य श्री भगवतो महापुरुषस्य महाजलोकमध्ये परिच्छयामानानाम् अनेककोटिब्रह्माण्डानाम् एकतमेव व्यक्ता अहदहङ्कारपृथिव्यस्तेजो वायुव्याकाशादिपुरनेरावृते अस्मिन् महद्ब्रह्माण्डकलाहकलिङ्गे
गंगा यमुना सरस्वती तुंगभद्रा गोदावरी कावेरी परिशोभितस्या भूमण्डलस्य होबरी भूर्भुवस्वर्णः गणपतस्य तिलोकानां भागे संस्कृतस्य वाक्यन्दतमसाहवितसमुपसूर्यग्रहतेजसा प्रकाशितेन लोकालोकचलेन वलयितस्य जम्बू दक्षा कुशा क्रौञ्चा शाखा शाल्मये पुष्कराख्य सप्तद्वीपैः प्रमुदितस्य लवने क्षुसुरसन्तुरधिक्षीर शुद्धोदकमानसार्थिकसरोवरैः विराजितस्य गङ्गायमुना सरस्वती नदीभिः परिशोभितस्य भूमण्डलस्य होपरि भूर्भुवस्वर्णहरिणस्तस्य तिलोकानां भागे संस्कृतस्य तद्भिः द्वाराध्यक्षैः चन्दादिद्वारपालैः परिसेव्यमानस्य तद्भिः ॐ द्वाराध्यक्षैः चन्दादिद्वारपालैः परिसेव्यमानस्य तद्भिः भगवतो वासुदेवस्य अव्याहतदिव्यात्मे प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयप्रार्थे सृष्टिकमलाहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमे काले पञ्चद्वीपे रमणीकवर्षे अग्रगण्ये निलोहस्नेहपात्रे तस्मिन् वर्तमाने व्यवहारिके चान्द्रमाणेन अस्य प्रभवषष्टिसंवत्सराणां मध्ये श्रीमतिश्री विकारिणां संवत्सरे उत्तरायणे शिशिरऋतौ फाल्गुनमासे शुक्लपक्षे त्रयोदश्यां शुभऋतौ वासरविस्पृष्टः स्थिरवासरयुक्तायां शुभनक्षत्रशुभयोग शुभकरणे एवं गुणसकलविशेषेण निष्ठाय तस्यां शुभतिथौ श्रीभगवताज्ञया भगवद्गैकर्यरूपं श्रीमहालक्ष्मीदेवता प्रसादपरिपूर्णानुग्रहसिद्ध्यर्थं समस्तदेव्यप्रवाहार्थं माङ्गल्यधारणां करिष्ये ॐ भूम्योर्वरिणान्तरिक्षं हरित्वा उपस्थे जयदेव्यजयक्रिमन्नाथमन्नाभ्यायातवे आयुर्योत्तिष्ठिरक्रमदशनन्नाथं पुनः हितवञ्चप्रयं सुवाहा दुःखामग्राजदवास्तकङ्कायुश्रिये यज्ञस्य वहतिभिः अस्य प्राणादपादत्तं तस्करपुरोसना यज्ञन्महितस्वः निर्वाकुत्वप्रोपमन्यना यदवत्या सुकल्पमन्यदन्तवस्तोदीपयामसि यज्ञन्यपरोक्षस्य पृथिवीमनदर्पशे आदित्या विश्वे प्रत्येवावत्तिसमापदन्ति मेधिनी देवी वसुन्धराशां प्रसुरा देवी वासवे ब्रह्मावक्रसन्तुना विश्वात्तरितक्षर्मणाः देवी हिरण्यगर्भिणे देवे प्रसवरे सदने सत्यायने सीता समुद्रवती सावित्री हनो देवी मत्तङ्गी महीधरणी महोऽव्यतिष्ठात् शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणी द्रवज्ञे व्यापिनी सरसजयः वायुमती जलशयने धाराजा सत्यं परिमेधनी सोपरिदत्तं परिगाय कृष्णपत्नीं महिं देवीं माधवीं माधवप्रियां कृष्णाप्रेक्षकीं देवीं नमः व्यच्युतवरदधाम् ॐ धनुर्धनायै विद्महे सर्वसिद्धे च धीमहि तन्नो ददातु प्रचोदयात् वितन्ते पुण्डरीकाक्षा नमस्ते विश्वभावना नमस्तेऽस्तु महादेव नमस्तेऽस्तु विश्वभावना नमस्तेऽस्तु ऋषिकेश महाप्रजा नमस्ते वासुदेवाय शान्तानन्तरुदात्मने हरिप्रिय नमस्तुभ्यं शान्तिनिधये नमः महाविभूतिसंस्थाय नमस्ते परमात्मने चिन्मात्ररूपिणे तुभ्यं नमस्ते यन्तभूमये अनिष्टायस्तविष्टाय महिष्टाय च ते नमः नेदिष्टाय दविष्टाय क्षेपिष्टाय च ते नमः वर्षिष्टाय कनिष्ठाय च ते नमः पंचात्मने नमस्तुभ्यं सर्वान्तर्यामिने नमः कल्पनात्रोडरूपाय सृष्टिस्थित्यर्थहेतवे नमस्ते पुनरूपाय पुनरूपाय वर्तिने व्यस्ताय जगदस्ताय समस्तव्यस्तरूपिणे आदिमध्यान्तशून्याय तत्त्वदेव नमो नमः प्रणवस्पतिवाद्याय नमः प्रणवरूपिणे लोकयात्रा प्रसिद्ध्यर्थं सृष्टिब्रह्मादिरूपिणे
नमस्तुभ्यं संहारी मूर्तिभेदाय विष्णवे कृपाकैकर्मविद्वेषैरस्पुष्पवृक्षे नमः नमो ब्रह्मण्यदेवाय देवसां विधये नमः नित्यसाधारणानेकलोकरक्षापृच्छदा यजमानाय यज्ञाय इष्टव्याय नमो नमः विद्याफलात्मने तुभ्यं नमस्माध्याय शूलिने नमः परमहंसाय नमः सत्त्वगुणायते स्थिताय परमे व्योम्नि भूयो भूयो नमो नमः संसारसागरे घोरे विषयावर्तसंकुले अपारे दुस्तरे गाधे पतितंकरमभिस्मरैः अनादित्वैर्वेदं तया परया हरे मामुद्धरदया सिन्धो सिन्धोरस्मात्तदुत्साहात् उत्साहानि क्रियाहानि महानन्दहानं तदर्जुने क्षमस्व मम देवत्वमपराधसहोद्यसि अपराधसहस्रभाजनं भीमभुवार्णवोदरे अगतिक्षणारे सुपया केवलमहत्प्रसाद्गुरो जन्म प्रभुतिदासोऽस्मि शिष्योऽस्मि तनयोऽस्मि ते पञ्चस्वामि गुरुर्माता पिता च मम माधवा नाहमिदं प्रजानामि त्वां भजाम्येव केवलम् बुद्धैवं नय गोविन्दं मुक्तपायेन वर्त्मना त्वमेव वेत्ता श्रेयो मे नैतदेति ॐ श्री समस्तपरिवाराय सर्वदेवमङ्गलस्य विशिष्टाय नारायणाय नमः जीवन हेतुना बध्नामि शुभगे स्वस्ति नमो प्रतिष्ठितमस्तु
हरे ओम सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणि नमोस्तुते। हरि ओम हिरण्यपात्रं मधु पूर्णं दधाति मधुव्यवसानेति एकधा ब्रह्मणोपहरति एकथैव यजमान आयुस्तेजो दधाति। Am I okay here, guys? Or if you want. There is a one vegan there. Yeah. Hey, can you guys come up to the front though? Make them come to the front. Don't think that's gonna happen. I'll go wide. Tessa, stay long on this. Not bad, actually. वो भी बैठेगी ना, वो भी निशा भी उतरेगी. हाँ. Are you good there, Anna? Yeah, I'm gonna go wide. Okay. Like wide and horizontal. Hola. He's done it. चलो जी और ना Trying so hard to stay on your feet. Hey, you can take a break. Hey, Huh? you're at the top again. Take a what? I was like, you can. Oh. yes. विविधवत्तरः प्रतीयस्त्रीयज्ञस्तदा सोमो जगद्गन्धर्वाय स्वाहा पद्मये नमः।
ओम अग्नये गणपतये स्वाहा करिष्ये शुद्धेव कामस्य तुभ्यादि दक्षिणानां प्रतिगृहे मनसश्चित्तमाकूति वाचः सत्यमशीमैः पशूनां रूपमन्नस्य मयि श्रीश्वेतां यशः
ॐ प्रजापतिस्त्रियां यशः पुष्कयोर्दधात् स्वपम् श्रुत्वेव कामस्य तृप्त्यानि दक्षिणानां प्रतिगृहे मनसश्चित्तमापूतिं वाचः सत्यमशीमैः पशूनां रूपमन्नस्य मयि श्रीश्वेतां यशः पशवो मे काम Push it in. Wahala. Deja aquí. I'm like this. Dharmecha, Artecha, Kamecha, Dapi, Chirami, Dharmecha, Artecha, Kamecha, Dapi, Chirami, Dharmecha, Nati, Chirami, Nati, Sharikavyam, Dharmecha, Artecha, Kamecha, Nati, Charami, Dharmecha, Artecha, Kamecha, Nati, Charami, Dharmecha, Artecha, Kamecha, Nati, Charami. Nati, Chiritavyam. Just you can protect the dharma. Dharmecha means just you can both of you protect the dharma. Arthecha means is the financial ways also you can both of you understand and do both of you one way. And the Kamecha, there is no secrets, both of you in your life, so just you can share it in one way. So that is the meaning.
Sahi requested that we say vows to multicultural. So, Sahi, you never believe this story when I tell you, but it's true. After the first time I met you, I told one of my friends, wow, I would marry this girl. They told me I had no chance, but guess what? Here we are. Another one of our friends once told me, when Sahi is happy, the whole world smiles. When she's sad, the world cries with her. So now that I've convinced you to marry me, not only do I feel responsible for your happiness, the entire world is relying on me too. No pressure. Sahi, you're the best person I've ever met. And that may sound vague, but only because words are simply inadequate to describe how special of a person you are. Intelligent, caring, beautiful, talented. These are just a start. You make me better in every way and help me to develop qualities that I strive for. You're empathetic, patient, respectful, and positive. You always find ways to find beauty in the worst situations. All these reasons and more are why I always look up to you. My promise to you and your family is to try and be the best person possible every single day and to always love and care for you. Every day with you is a reason to be excited and optimistic about life. There's no other person I'd rather be on the steering wheel with. I love you. Eso, voy. Rápido. Hi. Mine is not as funny, but I'm gonna go ahead. Akshay, I dreamt about our wedding day over 3 years ago, and today it is my beautiful reality. There are no words I can use to describe how incredibly blessed I feel to be your wife. We didn't just get lucky, and our path here wasn't always easy. We grew together and learned to be kinder and better for each other, and continue to do that every day. We chose each other over every obstacle, and I want to promise to you today that I will always continue to choose you every day. I promise to support and encourage you, and I know that from this day forward, you will never walk alone. I promise to care for and love your family as I love my own. I promise to be your friend and confidant, to honor and cherish you in sickness, health, sorrow, and success. Finally, I promise to be as loving and caring for our future children as our mothers are to us. Akshay, my husband, you are my favorite, my everything, my beginning, and my end. I love you so much. Nobody in this venue does. Mine blew it off the wall. I'm gonna go puke up. You gonna go what? Okay.
Akshay and Sahitya, they are both of them actually, they are starting the life journey from here with these correct steps. Om Ekamishe Vishnu. This is the first round. This will be this both of you, Akshay and Sahitya. These are not both two persons. Actually, they are both persons is one soul. One soul becoming one Atma. Om Urja Vishnu Vetu. The second round. The second round should be both of them, respecting each side of the parents. Om Agniranah Padiputtigaha Nakshatram Devamindriyam Trinivrataya Vishnustvam Vetu. And this is the third round. This is not a single day commitment, it's a lifelong. It's a happiness and the prosperity constituting both of you together. Om Chattvarimayo Bhava Vishnustvam Vetu. Om Hiranyapatram Madho Purnam Dadhati Madhavya Saneti Ekadha Brahmano Bharati Ekadhaiva Ejamana Ayustejo Dadhati. Om Panchapashubhya Vishnustvam Vetu. And the fifth round, it should be supposed to both of you give the good children for the society. Om Anantaraya Sarvasto Vadirat Pravuttamamahar Bhavati Sarvasya Sarvasya Nitye Sarvameva Janānoti Sarvam Jayati Shankrutubhya Vishnustvam Vetu. This is the sixth round. Sixth round will be making happiness with the financial situations. Om Sakha Saptapada Bhava Sakhyam Tegame Khyaaste Mayautadagam Sama Anurata Bhava. Sakha Saptapada Bhava Sakhyam Tegameyagam Sakhyaaste Mayaushadagam Sama Anurata Bhava. This is the seventh step, which is the most important step on the life, because we have humans always, sometimes some person will be angry, some person will be happy. So when the situation comes first, both of you understand and lead the life together to be understand. There is no more arguments in life. So you have to be understand and close that in the life. Om Sakha Saptapada Bhava Sama Anurata Bhava Sama Anurata Bhava Sama Anurata Bhava. Sama Anurata Bhava Sama Anurata Bhava Sama Anurata. Om Sakyam Sakyam Megameyam Sakyaaste Mayaushadam
सा सामा अनुव्रता Arundhati Lakshmi, which is the Nakshatra Lakshmi, which is the date, and is very difficult to find out. Just if you come, just come a little forward, and you can look at this guy, and we can chant some mantras, and we can look at this guy. This side is better master. So, shoulder. And you have me right hand. So, hold the hand. And shoulder, you can see the star on this guy. So, you see just on the shoulder. Om Nirnapadakitrah Nakshatra Devamitriyam Yamasa Vishaksham Avilasanyotana Ismarashmaya Ismahamdirashmayaha Ismarashmabhaya Sakutiga Virvisamvasanaha Agarana Devasya Okay, you will start the stars. No more stars. Okay, yes. According to India time, we can see the stars, right? No, according to India time, we can see the stars, right? No, stars. Because this is the Arundhati Nakshatra, which is when we look at the star on the north side of the soil. So the new married couple, when they look at the star, they don't get any diseases in their life. So that is my please come on. I'll take it. हिरण्यपात्रं मधु पूर्णं दधाति मधुव्यवसानेति एकधा ब्रह्मणोपहरति एकधैव च मान आयुस्तेजो दधाति
Yeah, Mr. and Mrs. Goyal, give them big hand. आयुष्येन्द्रिये प्रतिष्ठति इमां तत्प्रमेघसौन्दर्याभिवृद्धिरस्तु Ladies and gentlemen, at this time we would like to welcome and congratulate the newlyweds. So let's give a round of applause. Let's give a round of applause. Mr. and Mrs. Goyal. आज से तेरी सारी गलियां मेरी हो गई, आज से मेरा घर तेरा हो गया। आज से तेरी सारी गलियां मेरी हो गई, आज से मेरा घर तेरा हो गया।